इयं संवार्ता जुलैमासविशिष्टं वार्तापत्रं वृत्तनिवेदिका डॉक्टर श्रीवरदा माळ्गे। कविकुलगुरु कालिदास संस्कृतविश्वविद्यालयेन प्रतिवर्षं पण्डित रामनारायण शर्म वैद्यानां स्मृत्यर्थं पण्डित रामनारायण शर्म आयुर्वेद संशोधन प्रतिष्ठानं स्थानीयजिल्हा प्रशासनं महाराष्ट्र पर्यटन विकासमण्डलं नागपुरम् इत्येतेषां संयुक्ततत्त्वावधाने महाकवि कालिदास संस्कृतवृत्ति राष्ट्रियपुरस्कारः प्रदीयते। संस्कृतक्षेत्रे अद्वितीयं योगदानं दत्तवद्भ्यः नवविद्वद्भ्यो महाकवि कालिदास संस्कृतवृत्तिपुरस्काराः विश्वविद्यालयेन आयोजिते पुरस्कारवितरणसमारोहे जुलै मासस्य 15 दिनाङ्के कालिदासदिनम् उपलक्ष्य रामटेके प्रदत्ताः। एते पुरस्काराः अन्ताराष्ट्रियसंस्कृतविद्वांसः, ज्येष्ठसंस्कृतविद्वांसः, युवसंस्कृतविद्वांसः चेति 3 वर्गेषु 2023, 24, 25 इति वर्षेषु आहत्य नवविद्वद्भ्यः मान्यवराणां शुभहस्ताभ्यां प्रदत्ताः। अन्ताराष्ट्रियसंस्कृतविद्वत्संवर्गे संस्कृतशिक्षाशास्त्रयोः अन्ताराष्ट्रियस्तरे ख्यातकीर्तयः प्राध्यापकाः चान्दकिरणसलुजावर्याः, संस्कृतव्याकरणशास्त्रे प्राच्यविद्यायां च अन्ताराष्ट्रियस्तरे विख्याताः विदुषः प्राध्यापकाः सरोजा भाटेवर्याः पुणे, तथा च संस्कृतव्याकरणे भाषाशास्त्रे संस्कृतप्राकृतभाषाशास्त्रयोः च मिशिगन विश्वविद्यालयस्य भूतपूर्वप्राध्यापकाः माधवदेशपाण्डेवर्याः, कैलिफोर्निया, अमेरिका इत्येतेभ्यः पुरस्काराः प्रदत्ताः। ज्येष्ठसंस्कृतविद्वद्वर्गे संस्कृतपत्रकारितायाः, भारतीयज्ञानपरम्परायाः, प्राच्यविद्याक्षेत्रस्य च अतुलनीययोगदानाय प्रख्यातसंस्कृतविद्वांसः श्रीनन्दकिशोरपत्तर्किनेवर्याः, संस्कृतस्य प्रख्यातविद्वांसः प्राध्यापकाः कालुरी हनुमन्तराववर्याः सिकन्दराबाद्, भारतीयदर्शनशास्त्रस्य विशेषज्ञाः प्राध्यापकाः कृष्णकान्तशर्ममहाभागाः च महाकवि कालिदास संस्कृतवृत्ति राष्ट्रियपुरस्कारेण सम्मानिताः। युवसंस्कृतविद्वत्संवर्गे प्रख्याताः युवविद्वन्मणयो डॉक्टर रामकृष्णपेजत्तायवर्याः, चाणक्यविश्वविद्यालयः बेङ्गलूरुः, विख्याताः वेदभाष्यकाराः भारतीयदर्शनशास्त्रविद्वांसः, पूर्णप्रज्ञसंशोधनमन्दिरस्य सञ्चालकाः प्राध्यापकाः वीरनारायणपाण्डुरङ्गिवर्याः बेङ्गलूरु, संस्कृतप्रचारप्रसारकार्येषु अग्रणीभूताः सम्भाषणसन्देशस्य सहसम्पादकाः डॉक्टर सचिन कठाळेवर्याः नागपुरं च महाकवि कालिदास संस्कृतवृत्ति राष्ट्रियपुरस्कारप्रदानेन सभाजिता अभवन्। अन्ताराष्ट्रियसंस्कृतविद्वद्भ्यः, ज्येष्ठसंस्कृतविद्वद्भ्यश्च प्रत्येकं 50,000 रूप्यकाणि तथा च युवविद्वद्भ्यः 25,000 रूप्यकाणि सन्मानपत्रं, राङ्कवं, श्रीफलं च प्रदाय विद्वांसः सदक्रियन्त। प्रमुखातिथयो मान्याः डॉक्टर पङ्कजचान्देवर्याः अवदन् यत् सर्वैः संस्कृतविश्वविद्यालयैः वैदेशिकविद्यार्थिभ्यः आङ्ग्लभाषया संस्कृतस्य अध्यापनम् आरभ्येत, येन संस्कृतं पठितुकामाः वैदेशिकविद्यार्थिनः संस्कृतविश्वविद्यालयान् प्रति आकृष्टा भवेयुः। वैश्विकपटले नाममुद्रां स्थापयितुम् आङ्ग्लभाषैव संस्कृतभाषायाः अध्यापनं भवेत्। तादृशी क्षमता प्राध्यापकैः वर्धनीया, तथैव संस्कृतविश्वविद्यालयाः अपि तदर्थं प्रयासरताः भवेयुः इति डॉक्टर चान्देवर्यैः साग्रहं प्रतिपादितम्। अध्यक्षीयभाषणे मान्याः कुलगुरवः डॉक्टर अतुलवैद्यवर्याः अवदन् यत् कविकुलगुरु कालिदास संस्कृतविश्वविद्यालयः वैश्विकस्तरे सुविख्यातः भवेत् इति मम इच्छा वर्तते। नालन्दाया इव वैभवं वारङ्गापरिसरेणापि लभ्येत इति हेतुना वयं प्रयत्नशीलाः। अद्य विश्वविद्यालये सत्कृताः सर्वे विद्वांसः
भारतस्य बौद्धिकसम्पदः सन्ति, तेषां सत्कारः तु अस्माकमेव सौभाग्यं। प्रत्येकं विद्वान् तत्तत् शास्त्रे निष्णातः अस्ति। तेषां भारतीयज्ञानपरम्परायै योगदानं महत्त्वपूर्णं, प्रशंसनीयं च अस्ति। अहं सर्वान् विदुषः अभिनन्दामि। कविकुलगुरुकालिदाससंस्कृतविश्वविद्यालयस्य संस्कृतभाषासाहित्यविभागः, ज्ञानभारतकेन्द्रं, संस्कारभारती नागपुरमहानगरं च इत्येतेषां संयुक्ततत्त्वावधाने रामगिर्याश्रमेषु इति शीर्षकान्तर्गतत्वेन कालिदासदिनम् उपलक्ष्य आयोजितस्य एकदिवसीयपरिसंवादस्य अङ्गत्वेन जुलैमासस्य 18 दिनाङ्के हेरिटेज् वाक् सांस्कृतिकपर्यटनं विशेषव्याख्यानञ्च सुष्ठुतया समपद्यत, यस्मिन् संस्कारभारत्याः विश्वविद्यालयस्य च आहत्य 100 सहभागिनः रामटेकस्थानि गुप्तराममन्दिरं, केवलनृसिंहमन्दिरं, कालिदासस्मारकम् इति च ऐतिहासिकस्थलानि व्यलोकयन्। तत्र च श्री शन्तनु इङ्ग्ळे महोदयेन, श्री प्रवीणयोगी महोदयेन च तत्रत्याः मूर्तिकलायाः विषये, डॉक्टर् देशमुखवर्येण पुरातत्त्वविज्ञानस्य विषये, प्रोफेसर् परागजोशी महोदयेन च साहित्यिकसम्पदो विषये सविस्तरं विवृतम्। महाकविकालिदासदिननिमित्तं विश्वविद्यालयपक्षतः नैकेषां विशेषव्याख्यानानाम् आयोजनम् अभवत्। बुटिबोरी नागपुरम् इत्यत्र विद्यमानस्य आयुर्वेदमहाविद्यालयस्य डॉक्टर् प्रगति वाघमारे महोदया आयुर्वेददृष्ट्या कालिदासस्य मेघदूते आयुर्वेदस्य वातपित्तकफसङ्कल्पनानां सम्बन्धं स्पष्टीकृतवती। तथैव संस्कृतभाषासाहित्यविभागस्य विभागाध्यक्षः प्रोफेसर् परागजोशी महोदयः कालिदासस्य भावविश्वम् इति विषये मनोवैज्ञानिकदृष्ट्या विश्लेषणम् अकार्षीत्। कालिदासस्य कुमारसम्भवे, अभिज्ञानशाकुन्तले, मेघदूते च भिन्नानि उदाहरणानि आदाय कालिदासस्य भावविश्वं मनोवैज्ञानिकदृष्ट्या तेन प्रकटितम्। विश्वविद्यालये नूतनतया प्रविष्टानां छात्राणां कृते शास्त्रविद्यागुरुकुलछात्रकल्याणविभागाभ्यां संयुक्ततया दीक्षारम्भकार्यक्रमः आयोज्यत। विश्वविद्यालयस्य सर्वविधविषयाणां ज्ञानं छात्राणां कृते भवेत् इति उद्देश्यम् आदाय एषः उपक्रमः प्रतिवर्षं प्रचाल्यते। गुरुपूर्णिमा अवसरे विश्वविद्यालयस्य वेदव्याकरणविभागतः सरस्वतीयागस्य आयोजनं, विश्वविद्यालये सर्वेषां गुरूणां सत्कारः, शास्त्रदीपिका व्याख्यानमालान्तर्गततया आदरणीयपण्डितकृष्णशास्त्री आर्विकरवर्याणां विशेषव्याख्यानस्य आयोजनं च अभवत्। राष्ट्रियसेवायोजनाद्वारा विश्वविद्यालये कर्करोगमुक्तभारतम् इति अभियानान्तर्गतत्वेन डॉक्टर् किरणसोनेकर् महोदयानां विशेषव्याख्यानं समभूत्। विश्वविद्यालयस्य महर्षि पाणिनि सङ्गणककेन्द्रप्रमुखाः डॉक्टर् राजीवरञ्जनमिश्राः उज्जयिन्यां महर्षि सान्दीपनि वेदविद्याप्रतिष्ठाने कार्यक्रमाधिकारीरूपेण नियुक्ताः। उत्कर्षसमारोहमाध्यमेन विश्वविद्यालयेन ते अभिनन्दिताः। संवार्ता समाप्ता। शुभदिनम्।